हरिः ॐ हिरण्यवर्णां हरणीं सुवर्णजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह ताम् आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषाणाम् अस्य पूर्वामृतमध्याम् हस्तिनादप्रमोदिनीं श्रियं देवीमुपव्वये श्रीमां देवी जुसुतां कांसोऽस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तमिहोपव्वये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं यं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो धियातो वनस्पतिस्तव विच्छोदविल्वः तस्य बलानि तपसानुदन्तो मायान्तरायाश्च वाया लक्ष्मीः उपेतु मां देवसखा कीर्तिश्मणिना सह प्रादुर्भूतोऽस्मि राशेष्टिं कीर्तिं ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिं समृद्धिं च वानृदमे गृहां गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करीषणीम् ईश्वरीं सर्वभूतानां ताविहोपव्वये श्रियां मनसा काममाकोतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीशयतां यसा कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपासयन्त सिद्धानि चिक्ले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह आद्रां व्याकरणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह आद्रावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यप्रभूतं गावो दास्योऽसां विन्देयं पुरुषाणां शुचिप्रयतो भूत्वा जुह्याजमन्वहं सूक्तां पञ्चदशर्धं च श्रीकामा सततं जपे या सा पद्मासनस्था विपुलगणितटी पद्मपत्रायताची गम्भीरावर्तनाभिस्तरभरणमिता शुद्धवस्तोत्तरीया लक्ष्मीर्दिव्यै गजेन्द्रै मणिगणिगचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता वसतु मम गृहे सर्वमङ्गलयुक्तां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौपाच्यभीतिमुद्रां करे वहन्तीं कमलासनस्तां बालार्वकोटिं प्रतिभान्ति नेत्रां भजेऽहमाद्यं जगदीश्वरीतां श्रीवर्चस्वमायुष्यमारोग्यमाविदाचो भवानं महीयते धनं धान्यं पशुं बहुकीर्तिलाभं सत्संवत्सरं दीर्घमायुः ॐ सत्तुनिपतितो मा पुनन्तो यत्र धीरा मनसा वाचमकृता अत्र सखाय सख्यानि जाते भद्रे सदाधिवाजे ॐ श्री महालक्ष्मी